బసవతారకం క్యాన్సర్ ఇన్స్టిట్యూట్ శంకుస్థాపనకు హాజరైన మంత్రి నారాయణ తుర్లూరులోని E7 రోడ్డును ఆనుకుని హాస్పిటల్ నిర్మాణానికి శంకుస్థాపన చేసిన చైర్మన్ నందమూరి బాలకృష్ణ దంపతులు హాస్పిటల్ శంకుస్థాపన పూజా కార్యక్రమాల్లో పాల్గొన్న మంత్రి నారాయణ 21 ఎకరాల్లో 500 బెడ్ల కెపాసిటీతో 750 కోట్లతో బసవతారకం క్యాన్సర్ హాస్పిటల్ నిర్మాణం आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वे नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योगमायतने अथो ये अनुभाषन्तमया गिरिशन्तमिराशीः यामिं रुद्रा अभितो दीक्षु शिलासमान् भवति एवं वेद योगमायतनं वेद आयतनवान् नारायणपरं ब्रह्म तन्नारायणः परः नारायणपरो ध्यानं नारायणः परः यच्चकिञ्चित् सर्वं दृश्यते सन्द्रजं शिलाभिस्तुलं पद्याकोशशनिवं तस्यान्ते सुशिरं सुअश्वं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वह्निशिखानीयव्यवस्थितः नीलतो यदमध्यस्थः दिद्युल्लेखे वभास्वरः नीवारशोकवत्तन्वीपीतावसद्यनुपमा अस्याः शिखाय मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिसेन्द्र स्वक्षरः परमस्वराट् यो मां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयन्यो वृष्णिरग्रमेधसरन्मादरः पुनः वितरञ्च प्रयन्सुवः परो वपमन्युना यदवर्त्य सुकल्पमग्ने तत्तव पुनः सहरय्यानिवर्तस्वाग्ने बिम्बस्वधारया विश्वर्षया विश्वदस्परि लेखस्सुलेखस्तेन आदित्या आज्यञ्जुषानावियुन्धुकेतस्सुकेतस्तेन आदित्या आज्यञ्जुषानावियुन्धविवस्वामुदुषं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हजातानि परिता बभूव यत्कामास्ते जुहमस्तन्नधिवाचि बृहस्पते अधियदर्योर्हाद्युमधिभाजिकृतमज्जनेषु यद्दीरयच्छवदर्थ प्रजातत तस्मात् सूत्रमिनन्तेः चित्रं ब्रह्मजिज्ञानं प्रथमं परस्तात् श्रीमदसुरुचो वेद मनःकृन्नस्तस्तावितनय्यमानवन्नादामन्त्रहेक्तैदं इदं विष्णुर्विचक्रमे त्रेधानि ददे फलं नमो यच्छानः शर्म सप्रथाः क्षेत्रस्य वरिणा वयं हिदेनेव जयामसि कामश्रं पोषयित्वा सुनामृतीदृशे अक्षरावरमे व्यमन्न अबाहुः अक्षरादिरुच्यते विपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् आतराय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्ननाय नमः भगवते
सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो नमस्ते रुद्रमन्यबहुतो नैषभे नमः नमस्ते अस्तु तन्मने बाहुभ्ये मदते नमः यादैष शिवतमा शिवं बभूवते तनुः शिवाशरम्याय तवदया नो रुद्रपुडया नाद्य रुद्र शिवा तनुरघोरापापकाशिनी दयानस्तनुभाषन्तमया गिरिशन्त विजामशीः यामिषगिरिशन्तस्ते विभाष्यस्तवे शिवां गिरित्रदान्तरमाहिवंसे पुरुषं जगतो शिवेन वचसा गिरिश गोप्याय च वट्याय च नमावर्षाय च वर्षाय च नमो मेघाय च विद्युताय च नमः क्रियाय च दव्याय च नमो वास्तव्याय च वास्तवाय च हरं हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय भीमाय च नमः अग्रे भधाय च दूरे भधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय अमायामध्यदोरसः अमहमस्वामश्यायनाय आयुषे दीर्घायुत्ताय गृह्णामि शतमानं भवति चन्द्रमास्तिरति दीर्घमायुः शिवेन्द्रिये प्रतिष्ठति पश्यति पुत्रजायते यस्येवं विदुषोऽन्यहोत्रं లేదు ఇప్పుడు కూడా బాలకృష్ణ గారి పూజలో ఉన్నాం. ఏం సార్ ఏమన్నా ఇదిగా చేస్తున్నాడా ఏంటి? వస్తాను ఆగండి సార్, వచ్చి కలుస్తాను నేను మిమ్మల్ని. రాజకీయాల్లో రాణించగలుగుతున్నాం.